ये त्वेतदभ्यसूयन्तः ये त्वेतदभ्यसूयन्तः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतं नानुतिष्ठन्ति मे मतं नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् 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 विद्धि नष्टान चेतसः विद्धि नष्टान चेतसः विद्धि नष्टान चेतसः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतं ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतं ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः ये त्वेतदभ्यसूयन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः।